सप्ताक्षर मंत्रस्य वामदेव ऋषिः त्रिष्टुप छन्दः वरुणो देवता आकार बीज उकार शक्ति मकार किलक वरुण पूजा कर्मणि विनियोगः। वं वं अंगुष्ठाभ्या नमः हृदयाय नमः। वं वं तरतनिभ्यं स्वाहा। शिरसि स्वाहा। मध्यमाभ्यं वौषट्। शिखाय वौषट्। औवं अनामिकाभ्यां कवचाय हुं। कनिष्ठाभ्यां वौषट्। नेत्राभ्यां वौषट्। ततः यौवं ततः वरुणाय नमः करतल पृष्ठाभ्यां अस्त्राय फटमङ्गन्यास्य ध्यान। वं पाणौ पाशं दधानं शशिमुकुटधर चारुभद्रासनस्थः पिष्टं तं पश्चिमस्यादिजलधिनत कुण्डलाभासिगण्डं मुक्ताहारौलसन्तं स्वां सुरुचिरमकरे भाजमानो च दिव्यः जादूभिः सव्यमानं बहुदुरितहर भावये सिन्धुनाथ। गणाधिपते वरुणाय नमः। तवाह्वयामि अत्रागच्छेह गच्छेह त्रिष्ठत्राधिष्ठान कुरु मम पूजा।